ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಬುಧವಾರವು ಶ್ರೀ ಗಣೇಶ ದೇವರ ದಿನ. ಇವತ್ತು ಬುಧವಾರದ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ. ಈ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ವೃದ್ಧಿಯೋಗ ಹಾಗೂ ಧ್ರುವಯೋಗದಲ್ಲಿ ಬಂದಿದೆ. ಇವತ್ತು ಎರಡು ಶುಭ ನಕ್ಷತ್ರಗಳಾದ ರೇವತಿ ನಕ್ಷತ್ರ ಮತ್ತು ಅಶ್ವಿನಿ ನಕ್ಷತ್ರವೂ ಇದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶ್ರೀ ಮುದ್ಗಲ ಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಗಣೇಶ ದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗಣೇಶಾವತಾರ ಮಂತ್ರ. ಇದು ಪಿತೃಪಕ್ಷದಲ್ಲಿ ಬಂದ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿಯಾದದ್ರಿಂದ ಈ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ತುಂಬ ಶಕ್ತಿಶಾಲಿಯಾಗಿದೆ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಮತ್ತು ರಾತ್ರಿ ಮಲಗುವ ಮುನ್ನ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ 4 ಲಕ್ಷ ಕೋಟಿ ಪಟ್ಟು ಜಾಸ್ತಿ ಫಲ ಸಿಗ್ತದೆ. ಅದು ಕೂಡ ತುಂಬಾ ಬೇಗ ಫಲ ಸಿಗ್ತದೆ. ಈ ಸಂವತ್ಸರ ಪೂರ್ತಿ ಆನಂದ ದೊರೆಯುತ್ತದೆ, ಪಶು ಭಯ ದೂರವಾಗ್ತದೆ, ಸರ್ವ ಸಂಪತ್ತು ದೊರೆಯುತ್ತದೆ, ಆಯುರಾರೋಗ್ಯ ರಕ್ಷಣೆಯಾಗ್ತದೆ, ಧಾನ್ಯದ ಕೊರತೆ ಅಂದರೆ ಆಹಾರದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ, ಅನಿಷ್ಟಗಳ ವಿರುದ್ಧ ಕವಚ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ಸಂಕಷ್ಟಗಳೆಲ್ಲ ತ್ವರಿತಗತಿಯಲ್ಲಿ ನಾಶವಾಗ್ತವೆ. ಈಗ ಶ್ರಾದ್ದ ಪಕ್ಷ ನಡೆಯುತ್ತಿರುವುದರಿಂದ ಇವತ್ತು ನಾವು ಶ್ರಾದ್ದ ಅಂದರೆ ಏನು ಎಂದು ತಿಳಿದುಕೊಳ್ಳೋಣ. ಯಾವುದನ್ನು ಶ್ರದ್ಧೆಯಿಂದ ಮಾಡ್ತಾರೋ ಅದನ್ನು ಶ್ರಾದ್ದ ಎಂದು ಹೇಳ್ತಾರೆ. ಶ್ರದ್ಧೆಯಿಂದ ಪಿತೃರಿಗೆ ತರ್ಪಣ ಕೊಡದಿದ್ರೆ ಅದು ಶ್ರಾದ್ದ ಎಂದು ಅನಿಸಿಕೊಳ್ಳುವುದಿಲ್ಲ. ಇವತ್ತು ಚಂದ್ರೋದಯ ರಾತ್ರಿ 8:22 ಆಗ್ತದೆ. ಹಾಗಾಗಿ ಉಪವಾಸ ಮಾಡಿದವರು ಈ ಸಮಯದ ನಂತರ ಚಂದ್ರದರ್ಶನ ಮಾಡಿ ಆಹಾರವನ್ನು ಸೇವಿಸಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇದರಲ್ಲಿ ಯಾವುದು ಪಿತೃಪಕ್ಷದ ಇನ್ನೊಂದು ಹೆಸರಲ್ಲ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ, ಶುಕ್ಲಪಕ್ಷ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶ್ರೀಕಂಠ ಮರಿಯಪ್ಪ. ಶ್ರೀಕಂಠ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಗಣೇಶ ದೇವರು ಯಾವ ಚಕ್ರದಲ್ಲಿ ವಾಸಿಸುತ್ತಾರೆ? ಎ, ಮೂಲಾಧಾರ ಚಕ್ರದಲ್ಲಿ, ಬಿ, ಅನಾಹತ ಚಕ್ರದಲ್ಲಿ, ಸಿ, ಸ್ವಾಧಿಷ್ಠಾನ ಚಕ್ರದಲ್ಲಿ, ಡಿ, ಮಣಿಪುರ ಚಕ್ರದಲ್ಲಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಬುಧವಾರ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ವಿಶೇಷ ಗಣೇಶಾವತಾರ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀ ಗಣೇಶಾವತಾರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಆನ್ಲೈನಿಂದ ಅಗರಬತ್ತಿ ಖರೀದಿಸುವವರಾದರೆ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಟ್ಯಾಗ್ ಮಾಡಿದ ಅಗರಬತ್ತಿಗಳನ್ನು ಖರೀದಿಸಬಹುದು. ಅಯೋಗೇ ಗಣರಾಜಸ್ಯ ಭಜನೆ ನೈವ ಸಿದ್ಧ್ಯತಿ ಮಾಯಾಭೇದಮಯಂ ಬ್ರಹ್ಮ ನಿರ್ವೃತ್ತಿಃ ಪ್ರಾಪ್ಯತೆ ಪರಾ ಸ್ವಾನಂದವಾಸಕಾರಿ ಸಾ ಗಣೇಶಾನಃ ಪ್ರಕಥ್ಯತೆ. ಅಯೋಗೇ ಗಣರಾಜಸ್ಯ ಭಜನೆ ನೈವ ಸಿದ್ಧ್ಯತಿ ಮಾಯಾಭೇದಮಯಂ ಬ್ರಹ್ಮ ನಿರ್ವೃತ್ತಿಃ ಪ್ರಾಪ್ಯತೆ ಪರಾ ಸ್ವಾನಂದವಾಸಕಾರಿ ಸಾ ಗಣೇಶಾನಃ ಪ್ರಕಥ್ಯತೆ. ಅಯೋಗೇ ಗಣರಾಜಸ್ಯ ಭಜನೆ ನೈವ ಸಿದ್ಧ್ಯತಿ ಮಾಯಾಭೇದಮಯಂ ಬ್ರಹ್ಮ ನಿರ್ವೃತ್ತಿಃ ಪ್ರಾಪ್ಯತೆ ಪರಾ ಸ್ವಾನಂದವಾಸಕಾರಿ ಸಾ ಗಣೇಶಾನಃ ಪ್ರಕಥ್ಯತೆ. ಅಯೋಗೇ ಗಣರಾಜಸ್ಯ ಭಜನೆ ನೈವ ಸಿದ್ಧ್ಯತಿ ಮಾಯಾಭೇದಮಯಂ ಬ್ರಹ್ಮ ನಿರ್ವೃತ್ತಿಃ ಪ್ರಾಪ್ಯತೆ ಪರಾ ಸ್ವಾನಂದವಾಸಕಾರಿ ಸಾ ಗಣೇಶಾನಃ ಪ್ರಕಥ್ಯತೆ. ಅಯೋಗೇ ಗಣರಾಜಸ್ಯ ಭಜನೆ ನೈವ ಸಿದ್ಧ್ಯತಿ ಮಾಯಾಭೇದಮಯಂ ಬ್ರಹ್ಮ ನಿರ್ವೃತ್ತಿಃ ಪ್ರಾಪ್ಯತೆ ಪರಾ ಸ್ವಾನಂದವಾಸಕಾರಿ ಸಾ ಗಣೇಶಾನಃ ಪ್ರಕಥ್ಯತೆ. ಅಯೋಗೇ ಗಣರಾಜಸ್ಯ ಭಜನೆ ನೈವ ಸಿದ್ಧ್ಯತಿ. मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते। अयोगे गणराजस्य भजनेनैव सिद्ध्यति। मायाभेदमयं ब्रह्मा निर्वृत्तिः प्राप्यते परा। स्वानन्दवासकारी सा गणेशानः प्रकथ्यते।